नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। अग्निसूक्त पुरुषसूक्त विचार व्याख्यानमालायां बोधिकायामस्यां वेदाध्ययनस्य फलं कीदृशम् इति विचारः अस्माभिः क्रियमाणः अस्ति। तत्र स्वतन्त्रतया स्वप्रमाणेन स्वतः प्रामाण्यस्य वेदस्य मंत्रब्राह्मणादि द्वैविध्यमापन्नस्य प्रामाण्यं तस्य अवश्यम् अध्येयत्वं प्रतिपादितं। तल्लक्षणानि दृष्टानि। तस्य तादृशस्य वेदस्य अध्ययनेन कीदृशं फलं जायते, उत दृष्टं फलं वा अदृष्टं फलम् इत्यत्र दृष्टफलव्यवस्थापनार्थम् अदृष्टफलशङ्कां करोति। अदृष्टं कुतो अनुभूतिमर्हति इति शङ्कां कृत्वा तदग्रे दृष्टं फलं साधयति। तत्र अदृष्टसाधकाः हेतवः तानि सूत्राणि अदृष्टार्थात् वधीतिः विहितत्वात्। यत्र शास्त्रम् अस्मान् विधत्ते कार्यं विधत्ते तत्र अदृष्टमेव फलं स्यात्। यतो हि दृष्टे फले तु तस्य करणम् अकरणं वा अस्मज्ञानादेव भविष्यति इति हेतोः विधानस्य अपेक्षा नास्ति। अतः यत्र शास्त्रं विधायकमस्ति तत्र फलम् अदृष्टं चिन्तनीयम्। भोजने विधानं नास्ति इति हेतोः तत्र दृष्टं तृप्तिफलं स्वीक्रियते। यत्र तु विधानमस्ति तत्र अदृष्टं फलम् अध्ययनस्य विहितत्वात् स्वाध्यायोऽध्येतव्यः इति न अध्ययनस्य विहितत्वात् तत्रापि अदृष्टमेव फलत्वेन वक्तव्यम्। तत्र अदृष्टं तु न श्रूयते खलु अध्ययनेन इदं फलं जायते इति। नित्यस्वाध्यायेन ब्रह्मयज्ञानुष्ठानेन किञ्चित् अदृष्टं जायते इत्युक्तं, किन्तु तत्फलम् अत्र योजयितुं शक्यते वा चेत् अतिदेशः कर्तव्यः। यत् फलं ब्रह्मयज्ञस्य उक्तं नित्यस्वाध्यायस्य तत्र ब्रह्मयज्ञस्य अनुष्ठानम् अक्षरप्राप्त्यात्मक अध्ययनेनैव भविष्यति इति हेतोः तस्य ब्रह्मयज्ञस्य यत् फलं येन विना यदनुपन्नम् इत्यनेन अक्षरग्रहणरूपाध्ययन अभावे ब्रह्मयज्ञानुष्ठानमपि न सम्भवति इत्यतः ब्रह्मयज्ञेन अस्यापि ग्रहणं कर्तव्यम्। आक्षिप्य ब्रह्मयज्ञस्य यत् फलं तत्फलम् अस्यापि भवति इति घृतकुल्यादिकं फलत्वेन कल्पनीयं राज्यशत्रुन्यायेन। कुतः दृष्टं फलं न कल्पिते? संस्कारः भवति खलु।
स्वाध्यायस्य दृढता भवति, पुरुषः संस्कृतो भवति इति चेत् संस्कृतस्य स्वाध्यायस्य क्रतौ विनियोगो नास्ति भोः। अतः संस्कृतस्वाध्यायस्य क्वचित् क्रतौ विनियोग अदर्शनात् प्राप्तेः अक्षरप्राप्तेः स्वतः पुरुषार्थत्व अभावाच्च इदं फलं नास्ति। संस्कृतस्वाध्यायस्य क्रतु विनियोगदर्शनात् प्राप्तेः पुरुषार्थत्वाच्च इति तृतीयो हेतुरुक्तः। अंगांगिभावतया साक्षात् फलजनकं नास्ति चेदपि परंपरया फलजनकं भवतु। यथा अर्थज्ञानं वेदस्य वेदार्थो ज्ञातव्यः इत्यस्ति, वेदार्थज्ञानेनैव अनुष्ठानादिषु वेदस्य उपयोगः भवति, तस्तेषु च अनुष्ठानेषु अर्थस्मरणपूर्वकम् उच्चारणं कर्तव्यम् इत्यपि अस्ति इति असकृत् अस्माभिः चिन्तितम्। अतः अर्थप्रमितिः अर्थज्ञानं विहितम्, अर्थज्ञानार्थम् आदौ अक्षरज्ञानम् अपेक्षते इत्यतः स्वाध्यायात् प्राप्तिः नाम अक्षरप्राप्तिः, अक्षरप्राप्त्या अर्थज्ञानम् इत्यतः स्वाध्यायस्य अध्ययनस्य इदं फलमस्ति खलु। स्वाध्यायप्राप्तिः या अस्ति सा अर्थप्रमितितया हेतुः इति परम्परया कारणत्वम् अस्ति इति चेत् यत् अन्यत् प्रति कारणं तस्य स्वतः प्रामाण्यं न भवति। तथा विषनिर्हरणादि कार्य विनियुक्त मंत्रवत् विषनिर्हरणं कार्यं तदर्थं कश्चन मन्त्रः उपयुज्यते इति चेत् इदानीम् अस्य मन्त्रस्य किं फलम् इति चेत् अर्थज्ञानम् इत्युच्यते वा विषनिर्हरणम् इत्युच्यते। अर्थज्ञानं कालान्तरेण शनैः शनैरपि भवितुमर्हति, किन्तु विषनिर्हरणार्थं सद्यः पठ्यते, तर्हि विषनिर्हरणमेव फलमिति वक्तव्यम्। तथा विषनिर्हरणकार्ये विनियुक्तस्य मन्त्रस्य तदेव फलम्, अन्यत् फलं वक्तुं न शक्यते। एवमेव स्वाध्यायः अस्ति, स्वाध्यायस्य अर्थज्ञानं फलम्, अर्थज्ञानेन क्रतौ विनियोगः इत्युच्यते, किन्तु स्वाध्यायस्य अन्यत्र विनियोगः अस्ति, ज्योतिष्टोमादिषु यज्ञेषु विनियोगः अस्ति इति हेतोः अन्याङ्गतया विद्यमानस्य अर्थप्रमापकत्वं नास्ति, अन्यत् तज्जनकत्वं न भवति। तदर्थमेव अयं मन्त्रः पठ्यते। यथा विषनिर्हरणार्थं मन्त्रपाठः एवं ज्योतिष्टोमादि यागार्थं मन्त्रपाठः, न तु अर्थज्ञानार्थम् इति हेतोः परम्परया फलम् इत्यपि वक्तुं न शक्यते। विषनिर्हरणादि विनियुक्तमन्त्रवत् अध्ययनाङ्गतया विनियुक्तानां ज्योतिष्टोमादिवाक्यानां न स्वार्थे प्रामाण्यम् इति तृतीयं सूत्रं। चतुर्थं सूत्रम् इति चेत् चतुर्थं सूत्रम् अन्याङ्गं नार्थप्रमापकम्। किमर्थं तथा? यत् अन्यस्य अङ्गतया अस्ति तत् अर्थप्रमापकं न भवति। अर्थस्य प्रमा अर्थप्रमाजनकम् अर्थप्रमापकम् अर्थबोधकं न भवति अन्याङ्गतया विनियुक्तत्वात्। इत्यतः स्वाध्यायप्राप्तिः अध्ययनस्य अन्यत्र विनियुक्तत्वात्, ज्योतिष्टोमयागे विनियुक्तत्वात् अर्थप्रमाजनकत्वं नास्ति। अतः अर्थविषयकज्ञानार्थम् अध्ययनं ज्ञानं तु विहितमस्ति। नाम परम्परया दृष्टं फलं साधयामि इति उक्तं तस्य खण्डनम् उच्यते। ज्ञानं तु सम्पादनीयं, ज्ञानार्थम् अध्ययनम् इति चेत् तर्हि तदेव फलं स्यात्, किन्तु अध्ययनस्य अन्यत्रापि विनियोगः अस्ति यागादिषु। तर्हि यागादिषु विनियुक्तस्य तदेव फलं स्यात्, विनियोगः एव फलं स्यात्, न तु तत् अर्थबोधजनकत्वम्, अर्थबोधः इति फलं न स्यात्। अन्याङ्गं न अर्थप्रमापकम्। अतः ज्योतिष्टोमादिषु उपयुक्तस्य मन्त्रस्य तत्र उपयोगः एव फलं, न तु अर्थबोधः इति।
अतः परम्परया दृष्टं फलं तु वक्तुं न शक्यते इति चेत् भो तत्र एवं चिन्तनीयम् अन्यस्य अङ्गं यदत् तदर्थप्रमापकं न भवति इति उच्यते इदं वस्तुतः अन्यस्य अङ्गत्वमेव न प्राप्नोति अध्ययनवाक्यम् अनन्याङ्गम् अध्ययनवाक्येन स्वाध्यायोऽध्येतव्यः इति अध्ययनवाक्यं यदस्ति तत् यदि न अन्याङ्गतया विनियोगश्चेत् तेन अधीतेन ज्योतिष्ठोपादिषु यजेत इति स्यात् किन्तु तथा एतदर्थम् अध्ययनं कर्तव्यम् इति नोक्तं स्वाध्यायः अध्येतव्यः इति नित्यतया विहितम् तत्र अङ्गत्वप्रति नाम तथा नित्यतया विहितस्य स्वाध्यायस्य साधनेन कालान्तरे विनियोगः बहुत्र अस्ति किन्तु तदर्थम् इदम् अध्ययनम् इति नास्ति भवता एवं चिन्त्यते विनियोगार्थम् अध्ययनं तर्हि विनियोगः एव फलम् यज्ञे विनियोगः एव फलम् अतः अर्थबोधः फलं न भवति इति चिन्त्यते खलु तथा नास्ति इदं कस्यचित् अङ्गं न भवति अध्ययनवाक्यम् अनन्याङ्गम् यदि विनियोगाङ्गतया पठनम् इति चेत् तद्वाक्यमपि सः विधिरपि अङ्गत्वबोधिका विधिः स्यात् अङ्गत्वबोधकः विधिः स्यात् तेन अङ्गस्य उपदेशः नास्ति अध्ययनमेव प्राधान्येन उपदिश्यते तत्र अतः उच्यते अध्ययनविधायकं तु वाक्यं स्वविहित अध्ययनस्यैव अङ्गम् स्वाध्यायः अध्येतव्यः इत्यनेन स्वाध्यायरूपः यः स्वाध्यायः नाम स्वाध्यायपठनार्थम् अध्ययनं कर्तव्यम् इत्यतः स्ववाक्येन यद् अध्ययनक्रिया विधीयते अध्ययनक्रिया अङ्गतयैव स्वाध्यायः विधीयते न तु अन्याङ्गतया ज्योतिष्ठोपाङ्गतया न विधीयते अध्ययनविधायकं तु वाक्यं स्वपदेन वाक्यं स्ववाक्येन विहिता या अध्ययनक्रिया अध्ययनक्रियायां कर्मत्वेन अङ्गतया उपदिष्टः स्वाध्यायः इति हेतोः अस्य अन्याङ्गत्वं नास्ति अन्याङ्गन्नार्थप्रमापकम् इत्युक्तम् इदम् अन्याङ्गमेव नास्ति अतः अध्ययनवाक्यम् अनन्याङ्गम् इदम् अन्यस्य अङ्गं नास्ति इति हेतोः दृष्टं फलं नास्ति दृष्टं फलं नास्ति यद्येवं तर्हि अध्येतव्यः इति तव्यप्रत्ययः एव न स्यात् किमर्थम् अध्येतव्यः इति अधिपूर्वक इण् धातोः इण् धातोः इण् अध्ययने यस्मात् तव्यप्रत्यये स च तव्यप्रत्ययः कर्मण्यर्थे भवति कर्मणि कारके भवति कर्मकारकं नाम किं स्यात् कर्तुरीप्सितमं कर्म इत्यादि सूत्रेण सामान्यतः कर्तृनिष्ठ व्यापारजन्य फलं फलाश्रयम् व्यापार प्रयोज्य फलाश्रयः तत्र अन्यत्र व्याकरणार्थं रक्षणादिकं क्रियते चेत् कर्तरि कश्चन व्यापारः तादृश व्यापारेण किञ्चित् फलं प्रयोज्यते तथा प्रयुज्यमानस्य फलस्य आश्रयः यः सः कर्मपदार्थः इत्युच्यते उक्तरीत्या अध्ययनस्य दृष्टं फलं भवता नोच्यते विनियोगः फलमिति नोच्यते यदि विनियोगः फलत्वेन अङ्गीक्रियेत तर्हि तादृशविनियोगस्य फलत्वं वक्तुं शक्यते तथा विनियोगस्य फलत्वं वक्तुं शक्यते चेदपि तादृशफलाश्रयत्वं पुनः स्वाध्यायस्य वेदभागस्य न स्यात्
अन्यद् अदृष्टं फलत्वेन उच्यते चेत् अदृष्टमपि अध्येतुरात्मन्युपजायेत न तु अध्ययने नाम अधीयमाने वेदे अदृष्टं नोपजायते। तर्हि अध्ययनम् इति क्रिया तया क्रियया यत्किञ्चित् फलं जायते चेत् तादृशफलस्य आश्रयः यः सः कर्मपदार्थः भवति। उक्तरीत्या स्वाध्याये न किञ्चित् फलमस्ति। घृतकुल्यात् इति देशः अदृष्टतया कल्प्यते चेत् अदृष्टमपि तत्र स्वाध्याये नोत्पद्यते। प्राप्तिः फलत्वेन वर्णयितुं न शक्यते इत्युक्तम्। विनियोगः इति कल्प्यते चेदपि विनियोगः इति फलम् इति चेदपि तत् फलं पुनः तस्मिन् यागे भवेत्। यागस्य कर्मत्वं स्यात् न तु स्वाध्यायस्य। अतः दृष्टफल अभावात् फलत्वे विवा अदृष्टस्य कर्माश्रयत्व अभावात् अध्येतव्यः इति तव्यप्रत्ययः एव न स्यात्। ननु एवम् अदृष्टार्थत्वे कर्मकारकभूत स्वाध्यायगत फलाभावात् कर्मकारकभूतं कर्मकारकत्वं तस्य अस्ति स्वाध्यायस्य स्वाध्यायः अध्येतव्यः चेत् कर्मकारकत्वं स्वाध्यायस्य कर्मकारकभूत कर्मकारकत्वं प्राप्तो यः स्वाध्यायः तस्मिन् स्वाध्याये विद्यमानं स्वाध्यायगतं स्वाध्यायगतं तत् फलं स्वाध्यायगतफलं स्वाध्यायवृत्तिफलं तादृशफलस्य अभावात् अध्येतव्यः इति कर्मवाची तव्यप्रत्ययः विरुध्येत। अयं च दोषः ममापि नाम अदृष्टफलत्वेपि अयं क्लेशः अस्ति। अदृष्टफलत्वेपि अयं क्लेशः चेत् दृष्टफलत्वे तु नैव वक्तव्यम्। यतोहि दृष्टं फलं तत्र वेदे न जायते खलु इत्यतः स्वाध्यायविधेः तव्यप्रत्ययान्तत्वमेव न स्यात्। कर्मकारकभूत स्वाध्यायगत फलाभावात् अध्येतव्यः इति कर्मवाची तव्यप्रत्ययः विरुध्येत इति चेत् तर्हि किं कर्तव्यं तत्र विभक्ति विपरिणामः अर्थविपरिणामः कर्तव्यः। कथं विपरिणामः सक्तुवत् करणपरिणामः। तत्र सक्तूञ्जुहोति इति वाक्यमस्ति। सक्तूञ्जुहोति इति वाक्येन सक्तूनां कर्मत्वं प्रतिपाद्यते। तत्र सक्तूञ्जुहोति इत्यत्र कर्मत्वेन प्रधानभूतान् सक्तून् उद्दिश्य होमरूपसंस्कारविधाने प्रतीयमानेऽपि कर्मपदार्थमुद्दिश्य क्रियायाः विधाने सत्यपि होमेन संस्कृतानां भस्मीभूतानां क्रियाप्रवृत्त्यनन्तरं तत्र विनियुक्तानां सत्तूनाम् अन्यत्र विनियोगः न भवति। अन्यत्र विनियोग अभावात् कर्मप्राधान्यं हित्वा सक्तुभिर्जुहोति इति करणपरिणामः कृतः। नाम सक्तूञ्जुहोति इत्यत्र यथा कर्मणः करणत्वेन परिणामः कृतः कथं कृतः अन्यत्र विनियोग अभावात् कृतः। एवमेव अत्र अधीयमानानां वेदानाम् अध्येतव्यः इति श्रुत्या अधीयमानानां वेदानां प्रधानतया अन्यत्र विनियोगः नास्ति। अतएव अन्याङ्गम् अध्ययनवाक्यम् अनन्याङ्गम् इत्युक्तम् एतदङ्गतया इति नास्ति। तर्हि अध्ययनं विधीयते अन्यत्र विनियोगः न दृश्यते। इदं सादृश्यं सक्तुभिः सह यथा सक्तूनां होमः विधीयते किन्तु होमसंस्कृतानां सत्तूनां पुनरन्यत्र विनियोगः नास्ति।
अत्र अध्ययनं विधीयते अध्ययनं संस्कृतस्य वेदस्य पुनरन्यत्र विनियोगः नास्ति इति सादृश्यात् सक्तोञ्जुहोति इत्यत्र यथा कर्मकारकस्य करणत्वेन परिणामः क्रियते एवं स्वाध्यायोऽध्येतव्यः इत्यत्रापि यद्यपि कर्मबोधकप्रत्ययः अस्ति तत्र करणत्वेन परिणामः अङ्गीकर्तव्यः स्वाध्यायेन अधीयेत स्वाध्यायकरणेन अध्ययनं कर्तव्यम् अध्ययनं केन स्वाध्यायेन करणेन इति करणत्वेन परिणामः कर्तव्यः सत्त्वत् करणपरिणामः सत्त्वञ्जुहोति इत्यत्र कर्मत्वेन प्रधानभूतान् सत्त्वनिर्दिश्य होमसंस्कारविधाने प्रतीयमानेऽपि होमसंस्कृतानां भस्मीभूतानां सत्तूनाम् अन्यत्र विनियोग अभावात् कर्मप्राधान्यं हित्वा त्यक्त्वा सत्तुभिर्जुहोति इति करणपरिणामः क्रियते करणपरिणामः कृतः एवम् अत्रापि कर्मगतयोः संस्कारप्राप्त्योः असम्भवात् नाम किमस्ति कर्मत्वं वेदस्य संस्कारो वा प्राप्तिर्वा फलत्वेन वक्तुं न शक्यते यदि अस्ति चेत् तत्र विनियोगः संस्कारार्थं प्राप्त्यर्थम् इति अन्यत्र विनियोगः सम्भवति कर्मगतयोः संस्कारप्राप्त्योः असम्भवादित्यनेन फलं कर्मणि नास्ति कर्मत्वेन यः पदार्थः अभिमतः तस्मिन् फलं नास्ति इति उच्यते कर्मगतयोः संस्कारप्राप्त्योः असम्भवात् फलाश्रयत्व अभावेन स्वाध्यायेन अधीयीत इति वाक्यपरिणामः कर्तव्यः अतः अध्ययनविधेः दृष्टं फलमिति किञ्चित् नैव वक्तुं शक्यते अध्ययनस्य विहितत्वात् संस्कारप्राप्त्योः फलत्वेन वक्तुम् अशक्यत्वात् अतः संस्कृतस्य वेदस्य अन्यत्र विनियोगो नास्ति अध्ययनवाक्यस्य अनन्याङ्गतया अन्यत्र विनियोगो नास्ति इति हेतोः संस्कारस्य वक्तुं न शक्यते प्राप्तेः पुरुषार्थत्वं नास्ति इति हेतोः दृष्टं फलं न सम्भवति इत्यतः अदृष्टमेव अत्र फलत्वेन कल्पनीयम् इत्याक्षेपे दृष्टफलव्यवस्थापनार्थमारभते इदानीं दृष्टफले सति अदृष्टफलं न कल्प्यम् इति सिद्धान्तः कथं दृष्टे तु न अदृष्टम् दृष्टे सम्भवति अदृष्टकल्पनायाः अन्यायित्वादितेन यदि दृष्टं सम्भवति चेत् तत्र अदृष्टं न कल्पनीयम् सम्यक् अस्ति किन्तु किं दृष्टं फलं सम्भवति किं तद् दृष्टफलं चेत् तदा दृष्टौ प्राप्तिसंस्कारौ यत् तत्र खण्डितं तस्यैव पुनः व्यवस्थापनं क्रियते स्म अयुक्ते संस्कारप्राप्ति इत्यनेन संस्कारप्राप्त्योः फलत्वं न सम्भवति इत्युक्तं तदेव फलत्वेन उच्यते दृष्टौ प्राप्तिसंस्कारौ कथं प्राप्तेः पुरुषार्थत्वं नास्ति इत्युक्तं प्रागेव तर्हि कथं फलत्वेन उच्यते चेत् साक्षात् पुरुषार्थत्व अभावेपि परम्परया पुरुषार्थत्वं भवत्येव अक्षरप्राप्तेः परम्परया पुरुषार्थत्वं कथं पुरुषार्थत्वं प्राप्त्या अर्थबोधः आदौ अक्षरप्राप्तिः अक्षरप्राप्त्या अर्थबोधो जायते इत्यतः जायते इति शेषः अतः अर्थज्ञानाङ्गतया अध्ययनस्य फलमस्ति अतः अक्षरप्राप्तिः फलत्वेन वक्तुं शक्या किन्तु तत्रापि उक्तम् अर्थज्ञानार्थम् अध्ययनमिति चेत् अन्यत्र विनियोगो न स्यात् यदि अन्यत्र विनियोगः अस्ति चेत् तदर्थमेव स्यात् अतः कर्त्वर्थता वा पुरुषार्थता वा अध्ययनविधेः इति चेत् उभयमपि अस्ति अतः दृष्टे प्राप्तिसंस्कारौ इत्यनेन प्राप्तिरूपं फलं भवति इति प्राप्तिफलव्यवस्थापनम् उच्यते आदौ अक्षरप्राप्तिः फलम् अक्षरप्राप्त्या अतः अध्ययनस्य साक्षात् दृष्टफलजनकत्वं नाम नास्ति प्राप्तिरेव किन्तु परम्परया
अध्ययनेन अक्षरप्राप्तिः अक्षरप्राप्त्या अर्थबोधः इत्यतः अर्थबोधरूपं फलं तु जायते अर्थबोधस्य अवश्यम् अपेक्षितः कृतौ अर्थज्ञानपूर्वकम् अध्ययनं कर्तव्यमिति हेतोः अतः अर्थबोधस्य दृष्टं फलं वक्तुं शक्यते दृष्टफलत्वं वक्तुं शक्यते यदि अर्थबोधार्थम् अध्ययनम् अर्थबोधः इति दृष्टं फलं भवति अर्थज्ञानपूर्वकं यज्ञे उच्चारणं कर्तव्यम् इत्यस्ति स्वतः प्रवर्तते याज्ञिकनियमान् पठित्वा होत्र मन्त्रः पठनीयः मन्त्रः एवं पठनीयः इति चेत् तर्हि अर्थज्ञानरूपफलम् अपेक्षते स च मन्त्रपाठोऽपि अपेक्षते तर्हि अर्थज्ञानमेव मुख्यं फलं परम्परया फलमिति चेत् कर्त्वर्थतयैव अध्ययने प्रवृत्तिसिद्धौ अध्ययनविधिः पुनः पृथक् व्यर्थः तदेव उच्यते प्राप्त्यार्थबोधः इत्यतः प्राप्तिरूपं फलमिति चेत् तादृशी कामना यस्य अस्ति सः अध्ययने प्रवर्तते तस्य प्रवर्तकं किञ्चित् वाक्यं नापेक्षते यथा भोजनविधिः तृप्तिकामः भोजने प्रवर्तते इतिवत् अर्थबोधे कामः यस्य अस्ति अर्थज्ञो भूयामिति तादृशः कामः यस्य अस्ति सः अध्ययने प्रवर्तते तर्हि स्वाध्यायोऽध्येतव्यः इति अध्ययनविधेः किं फलम् इति चेत् न च भोजनादिवत् अन्वयव्यतिरेकसिद्धत्वात् विधिवैयथ्यं शङ्कनीयम् यथा क्षुधितस्य तृप्तिकामस्य भोजने प्रवृत्तिः स्वतः सिद्धा तद्वत् यस्य अर्थज्ञानविषये इच्छा अस्ति सः स्वतः अर्थज्ञानार्थम् अर्थज्ञानहेतुभूत अक्षरप्राप्त्यर्थम् अध्ययने प्रवर्तते इति हेतोः अध्ययनविधेः वैयथ्यम् इति न शङ्कनीयम् फलमस्ति कीदृशं फलम् इति चेत् अवघातादिवन् नियमादृष्टाय विध्युपपत्तेः व्रीहीन् अवहन्ति इत्यत्र संस्कृतानां व्रीहीणां हविषि विनियोगः भवति हविर्निर्माणं भवति व्रीहिभिर्यजेत इत्यङ्गतया व्रीहीणां करणत्वं प्राप्नोति तर्हि व्रीहीन् अवहन्ति इति वाक्यं किमर्थं व्रीहि साक्षात् तुषविमोकम् अकृत्वा हविर्निर्वापणं न सम्भवति इत्यतः एव तुषविमोकः कर्तव्यः इति ज्ञाते सति व्रीहीन् अवहन्ति इति वाक्यस्य कथं फलम् इति नियमापूर्वम् नाम तुषविमोकः यथा कथञ्चित् कर्तव्यः इत्यस्य अर्थस्य सिद्धत्वेपि अवहननेनैव तुषविमोकं साधयेत् इत्यत्र अवहरणेन नियमापूर्वं जायते तादृशमपूर्वम् अन्येन न जायते इति नियमापूर्वफलत्वया यथा तस्य वाक्यस्य उपपत्तिः अवघातस्य उपपत्तिः उच्यते एवम् अत्रापि क्रतौ विषयबोधस्य अपेक्षा अस्ति अर्थज्ञानपूर्वकम् उच्चारणं कर्तव्यम् सम्यक् अस्ति होत्र मन्त्राः पठनीयाः ते च मन्त्राः अर्थस्मरणेन सह पठनीयाः अस्तु अर्थज्ञानार्थं सः प्रयते पाठार्थं च प्रयते पाठः यथा कथञ्चित् कर्तुं शक्यः इति चेत् तर्हि तत्र दोषापत्तिः इति शीघ्रे शिरः कम्पी तथा लिखितपाठकः अनर्थज्ञोऽल्पकण्ठश्च षडेते पाठकाधमाः इत्यत्र अनर्थज्ञत्वं यथा पाठकाधमत्वं बोधयति एवं लिखितपाठकोऽपि पाठकाधमः इत्युच्यते लिखितपाठकत्वमपि अस्य युज्येत यदि अध्ययनविधेः अभावे यतः क्रतौ मन्त्रः पठनीयः
स च अर्थस्मरणपूर्वकं पठनीयः इत्युक्तं। सः मन्त्रः कथम् अध्येतव्यः इति विधिः नास्ति खलु। सः मन्त्रः यथागतमिति पठितुं शक्यते। बहवः उपायाः सन्ति खलु। अस्मादेव अध्ययनं कर्तव्यम् इति नियमो नास्ति। अतः यस्मात् कस्माच्चित् अधीयते, यो बहिष्कृतः अथवा यः ब्राह्मणाधमः वा, यस्य योग्यता नास्ति, जातिसाङ्कर्यादिना दुष्टो वा, तस्मादपि अध्ययनापत्तिः। कथञ्चित् अध्ययनावतिः, अकाले अध्ययने अनध्ययनेपि। कथम् अधीतमिति विचारः नास्ति, कथं पठ्यते इति विचारः इति स्यात् यदि अध्ययनविधेः अभावे। एवं स्थितौ अध्ययनविधिः आगत्य बोधयति। मन्त्राः पठनीयाः, ते च मन्त्राः नियमयुक्ताध्ययनेन सम्पादिताः स्युः। यथा व्रीहिभिर्यजेत इत्यनेनैव व्रीहीणां लाभे सति तत्र तुषविमोकस्य कर्तव्यत्वं ज्ञातम् इति चेदपि तत्र बहवः उपायाः सन्ति इति चेदपि अवहननेनैव तुषविमोकः कर्तव्यः इति नियमापूर्वजनकत्वं यथा अस्ति। नियमापूर्वजनकत्वं यथा व्रीहीण वहन्ति इति वाक्यस्य, अतः अवहरणेनैव तुषविमोकं साधयेदिति यथा फलमस्ति तस्य वाक्यस्य, एवम् अत्रापि कर्त्वर्थतया कर्त्वङ्गतया मन्त्राणां विनियोगेऽपि तत्र अर्थस्मरणपूर्वकं मन्त्राणाम् उच्चारणं कर्तव्यम् इति नियमे सत्यपि ते मन्त्राः कथं पठनीयाः इति नियमाभावे यथा कथञ्चित् अध्ययने प्राप्ते तत्र नियमयुक्तस्वाध्यायः कर्तव्यः इत्यर्थम् अध्ययनविधिः। नियमापूर्वजनकतया तस्य फलं भवति। विधिर्नियत्या यत्तूक्तं संस्कृतस्य स्वाध्यायस्य विनियोग अदर्शनात् न संस्कारः। अतः संस्कृतस्य स्वाध्यायस्य न किञ्चित् फलमस्ति इति हेतोः संस्कारः फलं न भवति, नाम संस्कारः फलं न भवति चेत् संस्कारसिद्धिः कृत्वध्ययन विधिद्वयोपादानात्। संस्कारसिद्धिः फलं यतः विधिद्वयोपादानम् अस्ति। क्रतुविधिः अध्ययनविधिः इति विधिद्वयोपादानात् संस्कारः फलं। कथं? क्रतुविधयो हि विषय अवबोधम् अपेक्षमाणाः तदवबोधे स्वाध्यायं विनियुज्यते। क्रतौ पठितानां मन्त्राणां विनियुक्तानां मन्त्राणां विषय अवबोधं विषयज्ञानम् अपेक्षमाणाः। विषयज्ञानम् अपेक्षितेषां मन्त्राणाम् इति चेदपि केषां मन्त्राणाम् इति तत्र ज्ञेयत्वेन मन्त्राणां विनियोगः। विषय अवबोधम् अपेक्षमाणाः तदवबोधे ज्ञाने फले स्वाध्यायं विनियुज्यते। विषयावबोधः कथं स्यात्? स्वाध्यायेन भवेत्। नाम विषयबोधाङ्गानां मन्त्राणां, नाम येषां मन्त्राणाम् ये मन्त्राः पठनीयाः ते च अर्थज्ञानेन पठनीयाः। अर्थज्ञानं कथं कर्तव्यम्? अक्षरप्राप्त्या। अक्षरप्राप्तिः कथं? स्वाध्यायेन। इत्यतः अङ्गतया विहितज्ञानार्थं हेतुतया विद्यमानानां मन्त्राणां पाठसिद्ध्यर्थम् अध्ययनं स्वाध्यायं विनियुञ्जते क्रतुविधयः। तथा च यागार्थं सम्प्रति किमपेक्षितं? मन्त्रः पठनीयः, स च मन्त्रः अर्थज्ञानेन पठनीयः इति अर्थज्ञानं च अपेक्षितं। सः मन्त्रः कथं पठनीयः इति नास्ति, मन्त्रस्य अध्ययनं नाम यागकाले पठनकाले अर्थज्ञानेन पठनीयमिति चेदपि
तद्धेतुकतया अक्षरप्राप्तिः कथं सम्पादनीया इति कश्चित् विधिर्नास्ति अध्ययनविधेः अभावे अध्ययनविधिं त्यक्त्वा तर्हि किं स्यात् यथा कथञ्चित् अध्ययने प्रसक्ते नियमयुक्तस्वाध्यायलाभार्थम् अध्ययनविधिः अध्ययनविधिश्च लिखितपाठादिव्यावृत्त्या अध्ययनसंस्कृतत्वं स्वाध्यायस्य गमयति स्वाध्यायोऽध्येतव्यः इति अध्ययनविधिः तर्हि किं करोति चेत् यागे अङ्गतया विहितानां मन्त्राणाम् अध्ययनं कथं कर्तव्यम् स्वाध्यायः संस्कृतः स्यात् तादृशसंस्कारप्राप्त्यर्थम् अध्ययनविधिः अतः व्यावृत्तिपूर्वकम् अध्ययनं कर्तव्यम् इति बोधयति अध्ययनविधिः तर्हि दोषव्यावृत्त्या किं जायते अध्ययने संस्कारः जायते अधीयमाने वेदे संस्कारः संस्कृतः स्वाध्यायः भवति असंस्कृतः नाम तद्भिन्नः नाम दोषयुक्तः भवति अतः क्रतौ विनियोगे सत्यपि क्रतुविनियोगमात्रेण वेदानां दृष्टफलाभावः विषनिर्हणादिकार्यविनियुक्तमन्त्रवतीति उक्तं तथा नास्ति क्रतु विनियोगे सत्यपि विनियुक्तानां मन्त्राणाम् अध्ययनं यथा कथञ्चित् कर्तुं शक्यम् इत्यनियमे प्राप्ते तत्र नियमापूर्वसम्पादनार्थम् अध्ययनविधेः उपयोगः इति हेतोः अध्ययनविधश्च लिखितपाठादिव्यावृत्त्या अध्ययनसंस्कृतत्वं स्वाध्यायस्य गमयति अतः उभयोपादानात् तत्सिद्धिः कृतविधिः अध्ययनविधिश्च इत्युभयोः विध्योः उपादानात् तत्सिद्धिः अध्ययनस्य संस्काररूपफलसिद्धिः ननु संस्कारो नाम अदृष्टातिशयः उक्तरीत्या सः अदृष्टातिशयः स च न स्वाध्यायगतः यतोहि अध्ययनं कथम् इति किल प्रश्नः अध्ययनक्रियायां संस्कारः अस्ति नाम अध्ययनक्रियाप्रयोजकः संस्कारः सः तादृशसंस्कृतः पुरुषः इति पुरुषे वा संस्कृतत्वं स्यात् अदृष्टविशेषः अध्ययने वा जायते कथञ्चित् वेदे स्वाध्यायभागे संस्कारस्य उत्पत्तिः इति नास्ति तर्हि पुनः कर्मत्वानुपत्तिः इति अस्ति तव्यप्रत्ययेन स्वपदोपात्त प्रकृत्यर्थभूत अध्ययनोपरक्त अपूर्वाभिधानात् स्वाध्यायोऽध्येत अध्येतव्यः इति तत्र तव्यप्रत्ययः विधिवाक्यं नाम विधिप्रतीतिः विधिबोधकानि लिङ्गानि लिङ्लकारः तव्यप्रत्ययः तद्धितः इत्यादि तृतीयप्रत्ययः इति तत्र तव्यप्रत्ययः यदा उच्यते स्वपदोपात्त तव्यप्रत्ययः नाम स्वपदं नाम तव्य इति प्रत्यय पदं शक्तं पदमिति तव्यप्रत्ययः पदम् उपात्तस्य या प्रकृतिः अधिपूर्वक इङ् धातुः तादृशप्रकृत्यर्थः अस्ति अध्ययनरूपार्थः तादृश अध्ययनोपरक्त अपूर्व अभिधानात् अतः अध्येतव्यः इत्यनेन अध्ययनगतापूर्वमेव अभिधीयते स्वाध्यायगतमपूर्वं नाभिधीयते तर्हि स्वाध्यायस्य संस्कृतत्वफलं कथं जायेत स्वाध्यायोऽध्येतव्यः इति वाक्येन अध्ययनस्य संस्काररूपं फलं जायते स च संस्कारः स्वाध्याये जायते इति चेत् स्वाध्यायगत बोधकः अयं तव्यप्रत्ययः कथं स्यात् यतोहि धातोरेव तव्यप्रत्ययः क्रियते तर्हि
धात्वर्थगतापूर्वस्य द्योतकः भवितुमर्हति बोधकः भवितुमर्हति स्वाध्यायगतापूर्वस्य विधायकम् इदं कथं भवितुमर्हति इति शङ्कायां प्रोच्यते तव्यः कर्मगा दृष्टवाची तव्यः प्रत्ययः कर्मगः कर्मबोधजनकः कर्मणि प्रत्यये विधिवेदि हेतोः तव्यः कर्मगः कर्मपदार्थबोधकः इति हेतोः कर्मणि यदपूर्वं यददृष्टं तद्बोधकत्वं तव्यप्रत्ययस्य भवति अत्र तव्यप्रत्ययस्य कर्माभिधायितया कर्मकारकस्य तव्यप्रत्ययं प्रति प्रकृत्यर्थात् अध्येतव्यः इति पदस्य स्वाध्यायेन सह सामानाधिकरण्यम् इत्यभेदः कथं तव्यप्रत्ययान्तेन कर्म विधीयते तत्कर्म किम् इत्येतत् स्वाध्यायः इत्यभेदः अस्ति खलु तर्हि प्रकृत्यर्थान्वितः यः स्वार्थः इति चेत् कर्मरूपार्थः भवति तादृशकर्मार्थेन सह अस्य अभेदः अस्ति स्वाध्यायस्य इति हेतोः तदभिन्नत्वं प्राप्तः यः स्वाध्यायः कर्मपदार्थेन अभिन्नतां प्राप्तः यः स्वाध्यायः तद्गत अपूर्वबोधकत्वं तव्यप्रत्ययस्य भवति अत्र तव्यप्रत्ययस्य कर्माभिधायितया कर्मकारकस्य तव्यप्रत्ययं प्रति प्रकृत्यर्थात् तव्यप्रत्ययं प्रति प्रकृत्यर्थात् अध्ययनादपि प्रत्यासन्नत्वात् प्रकृत्यर्थं तद् अध्ययनस्यैव तव्यप्रत्ययस्य प्रत्यासन्नत्वं केन अर्थेन सह चेत् अध्ययनेन स्वाध्यायेन अस्ति यतः कर्मबोधकत्वात् कर्मार्थेन सह अस्य अभेदः प्रकृत्यर्थेन सह भेदः इति हेतोः आसन्नत्वं प्रत्यासन्नत्वं तावत् कर्मपदार्थेन अस्ति तव्यप्रत्ययं प्रति प्रकृत्यर्थात् अध्ययनादपि कर्मपदार्थस्य कर्मकारकस्य प्रत्यासन्नत्वात् स्वाध्यायगतमेव अपूर्वं तव्यप्रत्ययः भवति तत् कथं धातोर्विहितः तव्यप्रत्ययः अन्यत्र विद्यमानस्य अपूर्वस्य द्योतकः बोधकः कथं भवेत् चेत् तत्रोच्यते अपूर्वस्य धात्वर्थजन्यत्व नियमेपि तदुपरक्तत्व अनियमात् तव्यप्रत्ययेन यदपूर्वं जायते तद् अपूर्वं धात्वर्थजन्यम् अपेक्षते इति नियमः अस्ति चेदपि तदुपरक्तम् अपूर्वम् अपेक्षते इति न निर्बन्धः अपूर्वस्य धात्वर्थजन्यत्व नियमेपि तत्र नियमः अस्ति धात्वर्थजन्यमेव अपूर्वं स्यात् इति नियमेपि तदुपरक्तत्व नियमात् धात्वर्थोपरक्तत्वं धात्वर्थसम्बन्धित्व नियमः नास्ति अतः धात्वर्थजन्यम् अन्यत्र विद्यमानमपि अपूर्वं बोधयितुं शक्नोति तव्यप्रत्ययः अतः स्वाध्यायोऽध्येतव्यः इत्यनेन कर्मपदार्थं प्राप्तः यः स्वाध्यायः तद्गतम् अपूर्वं प्रत्ययेन बोध्यते यच्चोक्तम् अन्याङ्गन्नार्थप्रमापकमिति तदसत् अन्यस्य अंगतया यदस्ति तद् अर्थप्रमापकं न भवति इत्युक्तं खलु तदपि दृष्टमेव यतः मन्त्राणां स्वतन्त्रादृष्टशेषाणां तथात्वं युज्यते इह तु स्वाध्यायाश्रितमदृष्टम् नाम यत्र मन्त्रात् स्वतः स्वतन्त्रतया यदृष्टं जायते तादृश अदृष्टोत्पादकतया मन्त्राः ये विनियुक्ताः नाम पौराणिकाः ये मन्त्राः वा अन्ये वा मन्त्राः
स्वतन्त्रतया तस्य किञ्चित् अदृष्टं फलत्वेन यत्र कल्प्यते तत्पराणां तत्शेषाणां तथा त्वं तस्य अन्याङ्गत्वात् तादृश अदृष्टाङ्गत्वेन अर्थप्रमापकत्वं न भवति इति युज्यते तेषु मन्त्रेषु। इह तु मन्त्राणां स्वतन्त्रादृष्टम् इति बलत्वेन नोच्यते, स्वाध्यायाश्रितम् अदृष्टम्। स्वाध्यायाश्रित अदृष्ट बोधकतया नाम तदङ्गतया प्रविष्टत्वात् नाम तत्परत्वात् अन्याङ्गन्नार्थप्रमापकमिति न्यायः अत्र न वक्तुं शक्यते। इह तु स्वाध्यायाश्रमदृष्टं तस्य च स्वाध्यायगत अक्षरसामर्थ्यसिद्धार्थावबोधे फले सति फलान्तरकल्पना अयोगात् प्रामाण्यस्य उपबृंहकमेव अदृष्टम् न तु प्रतिबन्धकमित्याह। स्वाध्यायगत अदृष्टसिद्धिश्च कथं भवति चेत् स्वाध्यायगत अक्षरसामर्थ्यसिद्धः यः अर्थः तादृश अर्थस्य बोधे फले फले विद्यमाने सति अन्यस्य अदृष्टस्य फलत्वेन कल्पनं न संभवति। तादृश फलप्राप्तये अयं मन्त्रः इति अन्याङ्गत्वं च वक्तुं न शक्यते। अन्याङ्गन्नार्थप्रमापकम् इत्यस्ति, किन्तु स्वाध्यायाङ्गतया विनियुक्तानां मन्त्राणाम् अन्याङ्गत्वं न भवति, स्वाध्यायापूर्वजनकत्वमेव भवति। इह तु स्वाध्यायाश्रितमदृष्टम् तस्य च स्वाध्यायगत अक्षर सामर्थ्य सिद्धार्थ अवबोधे फले सति विद्यमाने सति फलांतर कल्पना अयोगात् प्रामाण्यस्य उपबृंहकमेव अदृष्टम् न तु अर्थप्रमापकम् इति अर्थप्रमापकं न भवति इति न तु प्रतिबन्धकम्। स्वतन्त्रादृष्टशेषत्वात् न स्वार्थप्रमा प्रतिबध्यते। स्वतन्त्रादृष्टशेषत्वात् न स्वार्थप्रमा प्रतिबध्यते। वस्तुतः येषां स्वतन्त्रतया अदृष्टं फलत्वेन अस्ति तत्रापि अर्थप्रमापकत्वं न भवति इति न भवत्येव। अन्यत्र विनियोगो न स्यात् इति वक्तुं शक्यते, किन्तु अर्थप्रमापकत्वं नार्थप्रमापकम् इत्युक्तं खलु तत् क्वचिदपि मन्त्रे न स्यात्। यतोहि सक्तुन्यायविषये होमसंस्कृतानाम् अन्यत्र विनियोग असम्भवात् अदृष्टार्थत्वकल्पनात्वं करणत्वेन विनियोगः उच्यते। अत्र तु मन्त्राणां स्वतन्त्रतया अदृष्टं फलत्वेन अस्ति। यत्र अन्यदृष्टम् अन्यत् किञ्चित् अदृष्टं कल्प्यते तस्य च अनेन सह सम्बन्धो नास्ति चेत् तादृश अदृष्टजनकत्वं तादृशे अदृष्टे विनियोगः कर्तव्यः इति हेतोः विपरिणामः क्रियते। मन्त्राणां तु तथा नास्ति। स्वतन्त्र अदृष्टशेषत्वात् मन्त्राणां न स्वार्थप्रमा प्रतिबध्यते। अतः स्वार्थप्रमापकत्वं मन्त्राणां न भवति इति उक्तं तन्नैव सङ्गच्छते। अवश्यं अर्थबोधकत्वं भवत्येव, स्वार्थे प्रामाण्यं भवत्येव। अतः मन्त्राणां स्वार्थप्रमाबोधकत्वम् अस्त्येव, अर्थप्रमापकमिति दोषः नास्ति। सत्तुन्यायाद् विपरिणामः तर्हि तव्यप्रत्ययः नोपपद्यते, फलं नास्ति, अन्यत्र विनियोगो नास्ति इति हेतोः फलं नास्ति इति उक्तं खलु। मन्त्रेषु प्रत्येकम् अदृष्टरूपं फलमस्ति, स्वतन्त्रादृष्टशेषत्वम् अस्ति इति हेतोः वेदेऽपि संस्कारः जायते, किन्तु किं विशेषः कश्चित् भवति, अदृष्ट समूहेन अध्ययनस्य समाप्तिः भवति इति हेतोः संस्काररूपं फलं मन्त्रेषु जायते, संस्कृतत्वं स्वाध्यायस्य भवति इति हेतोः अध्ययनिष्टक्रियाजन्यं फलं मन्त्रगतापूर्वम् इति हेतोः मन्त्राणां कर्मत्वं सम्भवति,
अतः कर्म प्रत्यये विरोधो नास्ति, कर्मणि प्रत्यये विरोधो नास्ति। अतः यथाश्रुतोपपत्तेः न सत्तुन्यायः। सत्तुञ्जुहोति इत्यत्र सत्तुषु गत्यभावात् श्रुतं परित्यज्य अश्रुतं कल्पितान् नाम न इह तद्युक्तम्। तत्र गत्यभावात् विभक्तिपरिणामः क्रियते, अत्र तु गतिः अस्ति, मन्त्राणां कर्मत्वं वक्तुं शक्यते इति हेतोः अत्र विभक्तिपरिणामः न क्रियते। सत्तुषु गत्यभावात् तथा कल्प्यते। अतः मंत्राणां संस्कृतत्वं जायते, संस्कारो जायते अध्ययनेन, अध्येतु रक्षण प्राप्तिर्भवति इति हेतोः संस्कारस्य च प्राप्तेश्च अध्ययनफलत्वेन वर्णनं सम्भवति इति हेतोः दृष्टफलार्थमेव अध्ययनं, न त्वदृष्टार्थम्। अतः इत्थम् अध्ययनविधेः दृष्टार्थत्वं प्रसाद्य अर्थावबोधपर्यन्तान् निराकर्तुं पूर्वपक्षेति इति। अग्रे ईदृश अध्ययनस्य समाप्तिः केन भवति, अध्ययनविधेः प्रवृत्तिः कियत्पर्यन्तम् इति विचारः अस्ति। तं वयम् अग्रे चिन्तयिष्यामः। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थं। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।